and move the slide. Shri Gurubhyo Namaha, Shri Krishnaya Namaha. So today we will do the next 10 shlokas from 11 to 20. We will do a revision of all the 20 shlokas because we time last time. So moving on to the Dhyana shlokas first. Yeah. Has it gone off now? No. Okay. Recording has stopped. Suresh, any IT issues? Slides are also We can't see any slides. We cannot see slides, Suresh. Yes, thank you. Okay, let's start again. Record. Harihi Om Shri Gurubhyo Namaha Shri Krishnaya Namaha. Narayanam Suragurum Jagadekanatham. Kusuj, you want to copy to repeat? Yeah. Narayanam Suragurum Jagat Bhaktam Sakam Trajitamajam Vibhumadhyamisham Traiguണ്यवर्जितमजं विबुधा विभुमाद्यमीशं Vande नारायणं नमस्कृत्य Naram Chaiva Narottamam नरं चैव नरोत्तमं Devim Saraswatim Vyasam देवीं सरस्वतीं व्यासं Tato Jayamudiret. ततो जयमुदीरयेत् 11th shloka. Avajananti mam mudhaha अवजानन्ति मां मूढाः Manushim tanumashritam मानुषीं तनुमाश्रितम् Param bhavamajanantah परं भावमजानन्तः Mama bhutamaheshwaram मम भूतमहेश्वरम् Avajananti mam mudhaha Manushim tanumashritam Param bhavamajanantah Mama bhutamaheshwaram अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितम् परं भावमजानन्तः मम भूतमहेश्वरम् मोघाशामोघकर्माणः मोघाशामोघकर्माणः मोघज्ञानाविचेतसः मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः
प्रकृतिं मोहिनीं श्रिताः मोघाशामोघकर्माणः मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः मोघाशामोघकर्माणः मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम् ज्ञात्वा भूतादिमव्ययम् महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम् महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो माम् सततं कीर्तयन्तो माम् यतन्तश्च दृढव्रताः यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते यजन्तो मामुपासते एकत्वेन पृथक्त्वेन एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् बहुधा विश्वतो मुखम् ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञः अहं क्रतुरहं यज्ञः स्वधाहमहमौषधम् स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम्
अहमग्निरहं हुतम् अहं क्रतुरहं यज्ञः स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम् अहं क्रतुरहं यज्ञः स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम् पिताहमस्य जगतः पिताहमस्य जगतः माता धाता पितामहः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः वेद्यं पवित्रमोङ्कारः ऋक्सामयजुरेव च ऋक्साम यजुरेव च पिताहमस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः ऋक्सामयजुरेव च पिताहमस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः ऋक्साम यजुरेव च गतिर्भर्ता प्रभुः साक्षी गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् निवासः शरणं सुहृत् प्रभवः प्रलयस्थानम् प्रभवः प्रलयस्थानम् निधानं बीजमव्ययम् निधानं बीजमव्ययम् गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यहमहं वर्षम् तपाम्यहमहं वर्षम् निगृह्णाम्युत्सृजामि च निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन सदसश्चाहमर्जुन तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोमपाः पूतपापाः त्रैविद्या मां सोमपाः पूतपापाः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ति यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् ते पुण्यमासाद्य सुरेन्द्रलोकम्
अश्नन्ति दिव्यान् दिवि देवभोगान् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपाः भूतपापाः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपाः पूतपापाः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान्. Thank you, Kusumji. So we will start our revision from the first 10 shlokas, and if each one of you can chant 2 shlokas each, that would be good. So who wants to start first? I'll start. Yes, Ajit, please go ahead. Om Shri Paramatmane Namaha. अथ नवमोऽध्यायः राजविद्या राजगुह्ययोगः श्रीभगवानुवाच इदं तु ते गुह्यतमम् प्रवक्ष्याम्यनुसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात् राजविद्या राजगुह्यं पवित्रम् इदमुत्तमम् प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुम् अव्ययम्. Sorry, can I just do that again? Sorry, the second one. Rajavidya Rajaguhyam Pavitram Idamuttamam Pratyakshaavagamam Dharmyam Susukham Kartum Avyayam. Thank you. अश्रद्धदाना पुरुषः धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेषु अवस्थितः. Can I also go? चमस्तानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थः ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायु सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानि द्युपधारय. सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवश्यभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् Vasham Prakrutir Vashat. Can I do the last one again? Yes, okay. Prakrutim Swama Vashabhya Visrujami Punha Punaha Bhutagrama Mimam Krutznam Vasham Prakrutir Vashat. Krutsnam. Yeah, it is. Krutznam. Yeah. Okay. Can I go? Yes. Okay. न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हि हेतुनानेन कौन्तेय
जगद्विपरिवर्तते। Yeah. अवजानन्ति मां मूढाः मानुषिं तनुमाश्रितं परं भावमजानन्तः मम भूतमहेश्वरं कर्माणः मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः. I'll do the next two. Mahatmanastu mam partha दैवीं प्रकृतिम् आश्रिताः भजन्त्यन्यमनसः ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्त्यश्च मां भक्त्या नित्ययुक्ता उपासते. ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञः स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम् पिता अहमस्य जगतः माता दाता पितामहः वेद्यं पवित्रमोङ्कारः ऋक्सामयजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रवह प्रलयस्थानं निदानं बीजमव्ययम्. तपाम्यहमहं वर्षं निगृह्णाम्युसृजामि च. Sorry, Correct. Yeah, correct. could you Yeah. That's Nigrihnamyutsrujami cha. निगृहाम्यु So it's a h and a n together. So nigrihna. So there's a n, the निगृह्णा h. Myut, निगृह्णा myut, म्युत् you, ta, sa. Okay. म्युत्. Sorry. Yeah, it's okay. You were saying it correctly. Go ahead. Let's try again. तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहं जुनम् त्रैविद्यामासोमपाः पुतपाः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्रन्ति दिव्यं देवभोगान्. It's all gone wrong, I think. Yeah, no, it's fine. I think it's just the tune that will come. Traividya Mam Somapaf. You don't say the Visarga, so you just say fa instead of that. Okay, you want to just try that line? Traividyama somapa patapapaha. Yeah. Is that correct? Yeah. So, anyone else wants to try these slokas? I'll have a go on this one, 19 and 20, if that's okay, please. Yes, go ahead. तपाम्यहम् अहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहम् अर्जुन त्रैविद्या मां सोमपाः भूतपापाः
यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यं दिवि देवभोगान्. Thank you. That's great. Okay. Any doubts or anything in this section? So, sorry, Veena, Neetaji, could you just do the first line of the 20th one? Is the Somapa Pa? Puta papaha. So, sorry, if you could just recite that once more. Yeah, I'll chant the whole one. Traividyamam somapah puta papaha yajnairištva swargatim prarthayante te punyamasadya surendra lokam ashnanti divyan divi deva bhogan. Thank you. Okay. If there are no further doubts, then we'll close this session. Shri Krishna Arpanam. Thank you everyone for joining. Thank you. Hare Krishna.